श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। विंशः सर्गः प्रणय प्रार्थना सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैः न्यदर्शयत रावणः साकारैर्मधुरैर्वाक्यैः न्यदर्शयत रावणः सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैः न्यदर्शयत रावणः। मां दृष्ट्वा नागनासोरो गूहमानास्तनोदरम् मां दृष्ट्वा नागनासोरो गूहमानास्तनोदरम् अदर्शनमिवात्मानम् भयानेतुं त्वमिच्छसि अदर्शनमिवात्मानम् भयानेतुं त्वमिच्छसि मां दृष्ट्वा नागनासोरु गूहमानासनोदरम् अदर्शनमिवात्मानम् भयानेतुं त्वमिच्छसि। कामये त्वां विशालाक्षी बहुमन्यस्व मां प्रिये कामये त्वां विशालाक्षी बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे कामये त्वां विशालाक्षी बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे। नेह केचिन्मनुष्या वा राक्षसा कामरूपिणः नेह केचिन्मनुष्या वा राक्षसा कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तः समुत्थितम् व्यपसर्पतु ते सीते भयं मत्तः समुत्थितम् नेह केचिन्मनुष्या वा राक्षसा कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तः समुत्थितम्
स्वधर्मो रक्षसां भीरु स्वधर्मो रक्षसां भीरु सर्वथैव न संशयः सर्वदैव न संशयः स्वधर्मो रक्षसां भीरु स्वधर्मो रक्षसां भीरु सर्वथैव न संशयः सर्वदैव न संशयः गमनं वा परस्त्रीणां गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा हरणं सम्प्रमथ्य वा गमनं वा परस्त्रीणां गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा हरणं सम्प्रमथ्य वा स्वधर्मो रक्षसां भीरु सर्वदैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैतद् अकामां तु एवं चैतत् अकामातु न त्वां स्प्रक्ष्यामि मैथिली न त्वां रक्ष्यामि मैथिली एवं चैतद् अकामां तु एवं चैतत् अकामां तु न त्वां स्प्रक्ष्यामि मैथिली न त्वां रक्ष्यामि मैथिली कामं कामशरीरे मे कामं कामशरीरे मे यथा कामं प्रवर्तताम् यथा कामं प्रवर्तताम् कामं कामशरीरे मे कामं कामशरीरे मे यथा कामं प्रवर्तताम् यथा कामं प्रवर्तताम् एवं चैतत् अकामां तु न त्वां रक्ष्यामि मैथिली कामं कामशरीरे मे यथा कामं प्रवर्तताम् देवि नेह भयं कार्यं देवि नेह भयं कार्यं मयि विश्वसि हि प्रिये मयि विश्वसि हि प्रिये देवि नेह भयं कार्यं देवि नेह भयं कार्यं मयि विश्वसि हि प्रिये मयि विश्वसि हि प्रिये प्रणयस्व च तत्त्वेन प्रणयस्व च तत्त्वेन मैवं भूषोकलालसा मैवं भूषोकलालसा प्रणयस्व च तत्त्वेन प्रणयस्व च तत्त्वेन मैवं भूषोकलालसा मैवं भूषोकलालसा देवि नेह भयं कार्यं मयि विश्वसि हि प्रिये प्रणयस्व च तत्त्वेन मैवं भूषोकलालसा एकवेणीधराशय्या एकवेणीधराशय्या ध्यानं मलिनमम्बरम् ध्यानं मलिनमम्बरम् एकवेणीधराशय्या एकवेणीधराशय्या ध्यानं मलिनमम्बरम् ध्यानं मलिनमम्बरम् अस्थानेऽप्युपवासश्च अस्थानेऽप्युपवासश्च नैतान्यौपैकानि ते नैतान्यौपैकानि ते अस्थानेऽप्युपवासश्च अस्थानेऽप्युपवासश्च नैतान्यौपैकानि ते नैतान्यौपैकानि ते एकवेणीधराशय्या ध्यानं मलिनमम्बरम् अस्थानेऽप्युपवासश्च नैतान्यौपैकानि ते विचित्राणि च माल्यानि विचित्राणि च माल्यानि चन्दनान् अगरूणि च चन्दनान्नगरूणि च विचित्राणि च माल्यानि विचित्राणि च माल्यानि चन्दनान्यगरूणि च चन्दनान्यगरूणि च विविधानि च वासांसि विविधानि च वासांसि दिव्यान्याभरणानि च दिव्यान्याभरणानि च विविधानि च वासांसि विविधानि च वासांसि दिव्यान्याभरणानि च दिव्यान्याभरणानि च विचित्राणि च माल्यानि चन्दनान्यगरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पानानि महार्हाणि च पानानि शयनान्यासनानि च शयनान्यासनानि च महार्हाणि च पानानि महार्हाणि च पानानि
शयनान्यासनानि च शयनाद्यासनानि च गीतं नृत्तं च वाद्यं च गीतं नृत्यं च वाद्यं च लभ मां प्राप्य मैथिली लभ मां प्राप्य मैथिली गीतं नृत्तं च वाद्यं च गीतं नृत्यं च वाद्यं च लभ मां प्राप्य मैथिली लभ मां प्राप्य मैथिली महानानि च पानानि शयनान्यासनानि च गीतं नृत्यं च वाद्यं च लभ मां प्राप्य मैथिली स्त्रीरत्नमसि मैवं भूः श्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणम् कुरु गात्रेषु भूषणम् स्त्रीरत्नमसि मैवं भूः श्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणम् कुरु गात्रेषु भूषणम् मां प्राप्य हि कथं नु स्याः मां प्राप्य हि कथं नु स्याः त्वमनर्हा सुविग्रहे त्वमनर्हा सुविग्रहे मां प्राप्य हि कथं नु स्याः मां प्राप्य हि कथं नु स्याः त्वमनर्हा सुविग्रहे त्वमनर्हा सुविग्रहे श्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणम् मां प्राप्य हि कथं नु स्याः त्वमनर्हा सुविग्रहे इदं ते चारु सञ्जातम् इदं ते चारु सञ्जातम् यौवनं ह्यति वर्तते यौवनं ह्यति वर्तते इदं ते चारु सञ्जातम् इदं ते चारु सञ्जातम् यौवनं ह्यति वर्तते यौवनं ह्यति वर्तते यदतीतं पुनर्नैति यदतीतं पुनर्नैति स्रोतशीघ्रमपामिव शीघ्रमपामिव यदतीतं पुनर्नैति यदतीतं पुनर्नैति स्रोतशीघ्रमपामिव स्रोतशीघ्रमपामिव इदं ते चारु सञ्जातं यौवनं ह्यति वर्तते यदतीतं पुनर्नैति स्रोतशीघ्रमपामिव त्वां कृत्वोपरतो मन्ये त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृट् रूपकर्ता स विश्वसृट् त्वां कृत्वोपरतो मन्ये त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृट् रूपकर्ता स विश्वसृट् न हि रूपोपमा त्वन्या न हि रूपोपमा त्वन्या तवास्ते शुभदर्शने तवास्ति शुभदर्शने न हि रूपोपमा त्वन्या न हि रूपोपमा त्वन्या तवास्ते शुभदर्शने तवास्ति शुभदर्शने त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृट् न हि रूपोपमा त्वन्या तवासि शुभदर्शने त्वां समासाद्य वैदेही त्वां समासाद्य वैदेही रूपयौवनशालिनी रूपयौवनशालिनी त्वां समासाद्य वैदेही त्वां समासाद्य वैदेही रूपयौवनशालिनी रूपयौवनशालिनी कप्पुमानति वर्तेत कप्पुमानति वर्तेत साक्षादपि पितामहः साक्षादपि पितामहः कप्पुमानति वर्तेत कप्पुमानति वर्तेत साक्षादपि पितामहः साक्षादपि पितामहः त्वां समासाद्य वैदेही रूपयौवनशालिनी कः पुमानति वर्तेत साक्षादपि पितामहः यद्यत् पश्यामि ते गात्रम् यद्यत् पश्यामि ते गात्रम् शीतांशु सदृशानने शीतांशु सदृशानने यद्यत् पश्यामि ते गात्रम् यद्यत् पश्यामि ते गात्रम् शीतांशु सदृशानने शीतांशु सदृशानने तस्मिन् पृथुश्रोणि तस्मिन् श्रुतश्रोणि चक्षुर्मम निबध्यते चक्षुर्मम निबध्यते तस्मिन् पृथुश्रोणि तस्मिन् पृथुश्रोणि चक्षुर्मम निबध्यते चक्षुर्मम निबध्यते यद्यत् पश्यामि ते गात्रम् शीतांशु सदृशानने तस्मिन् पृथुश्रोणि चक्षुर्मम निबध्यते भव मैथिली भार्या मे भव मैथिली भार्या मे मोह
मोहमेनं विसर्जय मोहमेनं विसर्जय भवमैथिली भार्या मे भवमैथिली भार्या मे मोहमेनं विसर्जय मोहमेनं विसर्जय बह्वीनामुत्तमस्त्रीणां बह्वीनामुत्तमस्त्रीणां ममाग्रमहिषी भव ममाग्रमहिषी भव बह्वीनामुत्तमस्त्रीणां बह्वीनामुत्तमस्त्रीणां ममाग्रमहिषी भव ममाग्रमहिषी भव भवमैथिली भार्या मे मोहमेनं विसर्जय बह्वीनामुत्तमस्त्रीणां ममाग्रमहिषी भव लोकेभ्यो यानि रत्नानि लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै सम्प्रमत्याहृतानि वै लोकेभ्यो यानि रत्नानि लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै सम्प्रमत्याहृतानि वै तानि मे भीरु सर्वाणि तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते राज्यं चैतदहं च ते तानि मे भीरु सर्वाणि तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते राज्यं चैतदहं च ते लोकेभ्यो यानि रत्नानि सम्प्रमत्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्य पृथिवीं सर्वां विजित्य पृथिवीं सर्वां नानानगरमालिनीं नानानगरमालिनीं विजित्य पृथिवीं सर्वां विजित्य पृथिवीं सर्वां नानानगरमालिनीं नानानगरमालिनीं जनकाय प्रदास्यामि जनकाय प्रदास्यामि तव हेतोर्विलासिनी तव हेतोर्विलासिनी जनकाय प्रदास्यामि जनकाय प्रदास्यामि तव हेतोर्विलासिनी तव हेतोर्विलासिनी विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् यो मे प्रतिबलो भवेत् नेह पश्यामि लोकेऽन्यं नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् यो मे प्रतिबलो भवेत् पश्य मे सुमहद्वीर्यम् पश्य मे सुमहद्वीर्यम् अप्रतिद्वन्द्वमाहवे अप्रतिद्वन्द्वमाहवे पश्य मे सुमहद्वीर्यम् पश्य मे सुमहद्वीर्यम् अप्रतिद्वन्द्वमाहवे अप्रतिद्वन्द्वमाहवे नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे सुमहद्वीर्यम् अप्रतिद्वन्द्वमाहवे असकृत् संयुगे भग्ना असकृत् संयुगे भग्ना मया विमृदितध्वजाः मया विमृदितध्वजाः असकृत् संयुगे भग्ना असकृत् संयुगे भग्ना मया विमृदितध्वजाः मया विमृदितध्वजाः अशक्ता प्रत्यनीकेषु अशक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः स्थातुं मम सुरासुराः अशक्ता प्रत्यनीकेषु अशक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः स्थातुं मम सुरासुराः असकृत् संयुगे भग्ना मया विमृदितध्वजाः अशक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः